பார்வதி ஹரநம பார்வதிபதையே ஹரரமஹாதேவாம் தென்னாலுடிசிவனே போற்றே இன்னாற்றவர்க்கும் இறைவா போற்றே ஏகம்பத்துரையந்தாய்ப் போற்றே பாகம்பென்னூரானாய் போற்றே காவாய்கனகத்திரளே போற்றி தேயிலீமலையானே போற்றி போற்றே வெற்றிவேல்முருனுக்கு அரோஹராம் சரிக நேசத் த் Яானம் சிதனே வரிஷ்டம் சர்바καல் யானம் பூசிதம் கோதகேனா அர்ணகுசும் மாலா விய தலம் போதரந்தம் மமாகரிதை நிவாசம் சரிகனேசம் நமாமே யdisciplinary Databக் கருக்காட்ருப்ப்பியா வியாடேவி சர்வமங்கலா தயோ Χோ சர்சுனனாக் सर्वतो जयमङ्गलं श्रीकान्तद्रिहिणोपमण्ड्युतपणस्कन्देन्द्रनन्द्यादयः प्राचीनागुरोऽपि यस्य करुणा लेसा गदा गुरपं त्वं सर्वादिगुरुं मनोक्यवपुषं मन्तस्मितालङ्कृतं चिन्मुद्राङ्गितमुद्रबाणिलं चित्ते शिवं गुर्महे ॐ ध्रुवन्दे राजावरुणो ध्रुवन्देवो बृहस्पतिः ध्रुवन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वत इवाविचाचलिः इन्द्रैवेहध्रुवस्तिश्च इगराष्ट्रमुद्धार्य अभिदिष्टप्रतन्यतः अतरे सन्धिचित्रवः इन्द्रविवृत्त आदिश्च सुमुहोतोस्तु हृद्य न सुमहोतोऽस्तु हृद्या स्म हव्यै नमसोऽभसत्य मित्रं देवं अस्तु अणोराधा विधावर्धयन्तः सञ्चीवेम सर्स्वीराः दीर्घायुष्यमस्तु सपवित्रपाणिः ॐ पवित्रं कृत्वा ॐ हा मात्मत्वाय स्वाहा ॐ हा विद्यादत्त्वाय स्वाहा ॐ हा शिवत्वाय स्वाहा शुक्लाम्बरधनं विष्णुं सधिवर्णं चतुर्भुजं प्रसन्नवधनं ध्याये सर्वविघ्नोपसान्तये वक्रतुण्डमहाकायसूर्यकोडिसमप्रव निर्विघ्नं गुरुवे देव सर्वकारे सर्वदा ॐ भूः भूर्भुवस्सुवरो नमोपार्त समस्त दुरिदक्षे द्वारा श्रीपरमेश्वरप्रीत्यं शिवशिवः शम्भोराग्नय्य प्रवर्तमानस्य अर्घ्यब्रह्मणः द्वितीयवराज्ञे श्वेतराकल्पे वैवस्वतमन्मन्तरे अष्टाविन्दलमे तलौके प्रथमे भाते जम्भूद्वीमे भारतवर्षे भरदकण्ठे मेरोः दक्षिणे पार्श्वे दण्डकारण्ये असिन्दकाप्ते वर्तमाने जवकारिके प्रभुवाते षष्ट्याः मध्ये इदाने श्रीमते मंगलकर अस्य देवदेव से महादेव से अखिलांडगौरी ब्रह्मांडनायक सृष्टि संहारत्रो भावानुग्रहकारक परमेश्वर से अनुग्रहात् अस्मिन् नगरे विद्यमानानां सर्वेषां महाजनानां क्षेमस्थैर्य वीर्यवदय सूर्य आयुरारोग्य शुभनक्षत्र शुभकरण एवं गुण सकलविशेषेडसिष्ठायाम् अस्यां तदेव लग्नं सुन्ददेव ताराबलं चन्द्रबलन्नदे वा विद्याबलं लीगौरीपदे अग्नि स्मरामि अद्य कर्ष्यमाणस्य कर्णः निर्विघ्नेन परसमात्यत्तम् आदौ विघ्नेश्वरपूजां करिष्ये आदौ विघ्नेश्वरपूजां करिष्ये पुण्य सर्वेभ्यो ब्राह्मणेभ्यो नमः अक्षतामुत्रधो निरस्य ॐ हाम् अनन्ताय नमः ஓம் ஹாம் தர்மாய நமஹா் ஓம் ஹாம் ஞானாய நம ஓம் ஹாம் நமஹா கணமதியாசனாய ஓம் ஹாம் ஓம் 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 ஹாம் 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 பத்மாய கணமதிமூர்த்த ஆவாண சன்னிதானி துர்ந்தனவண்டயே முத மகரவாகனாய நம वस्त्रयज्ञोपवीत आभर्णाते ते इमानिक्षतानि समर्पयामि गन्धान्दा रयमि हरिद्राग्मसमर्पयामि पुष्पमाणा समर्पयामि पुष्पैः पूजयामि ॐ गणा आन्त्वा गणपतिगं हवामहे कविं कवीना उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आणशृण्वोतिभिः सीदसादनम् ॐ श्रीमहागणपतयै नमः ॐ भद्रं भद्रङ्गर्णे विसृणयामदेवाः भद्रम्बस्ये माक्षभिजत्राः श्रीरङ्गे एस्तुष्टुवाहुंसस्तनोभिः विषेमदेव हि तैयदायुः सुस्तिन इन्द्रो वृद्धस्रवाः सुस्तिनः पूजा विश्ववेदाः सुस्ति नस्ताक्षो अरिष्टणेमिः सुस्ति नो बृहस्पतिर्ददातु ओम शांति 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 ओम अथ गणेशा तर्व शीशं या ओम नमस्ते गणपतये तुमेव प्रत्यक्षम तत्वमसि तुमेव केवलं कर्तासि तुमेव केवलं धर्तासि तुमेव केवलं हर्तासि तुमेव सर्वं कल्पितं ब्रह्मासि तुम साक्षात् आत्मा कृतं वच्मि सत्यं वच्मि अवत्वम्बाम् अववक्तारम् अवस्रोतारम् अवधातारम् अवधातारम् अवाणोचानुममशिष्यम् अवा अवपश्चाता आदे अवपुरस्ता आदे अवोत्तरा ता आदे अवदक्षिणाता आदे आदे सर्वतो मां पाहि पाहि समन्तात् तुम्भामयस्त्वं जिन्मयः तुमानन्दमयस्तं ब्रह्ममयः तुं सक्षिदानन्धात्वितीयोऽसे तुं प्रत्यक्षं ब्रह्मासि तुं ज्ञानमयो विज्ञानमयोऽसे सर्वं जगदं त्वत्तो जायते सर्वं जगदं त्वत्तः सृष्टते सर्वं जगदं त्वयि लयमेस्ते सर्वं जगदं त्वयि प्रत्ययते तुम भूमिरापो न लोलिलो नमः तुम चत्वारि वा आक्पदाने तुम गुणत्रयातीतः तुम वश्चात्रयातीतः तुम देहत्रयातीतः तुम कालत्रयातीतः तुम मूलाधारस्थितो नित्यं तुम सत्यत्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं वृद्धश्च इन्दश्चमग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्सुवरो गृणातीं पूर्वमुच्चाय वर्णादीं तदनन्तरम् अणुस्वारपरतरः अर्धेन्दुलसितं तारेण रुद्धं एदत्तमस्वरूपं गकारपू ऊर्वरूपम् अकारो मध्यमरूपम् अणुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् आदःसन्धानं सगुम्मिता सन्धिः सैसा ग्नेशविद्या गणकरसिः निर्घाय त्रे चन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रदुण्डाय धीमहि तन्नो दन्ति प्रचोदया आत् एकदन्तं च दृहस्तं प्रदन्म हस्ते वरदम् हस्ते बिब्राणमोषकध्वजम् रत्तं लम्बोदரம் सोर्पगन्नकं मृत्तवाससं रत्तगन्धानिलिताङ्गं रत्तपुष्पैसुभोसितम् भक्तानुकंपिनं देवं जगत्कार नमच्छुतम आविरभोदिन्दिष्यदो प्रगते ए पुरुषापरम एवम ध्यायति यो नित्यं स योगे योगितां नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय विघ्न विनाशने शिवसुताय श्रीवरदमूर्त नमो नम ये दर्वशीर्ष्योदीते स ब्रह्मपूजा कल्पते सर्वतः सुख में सर्व्ने सपंच महा आ प्रमुच्य सायम या नो दिवस या नो रात पन्नाशयते प्रात प्रयुंजा पापो, पापो भवते सर्वत्राधीयानो पविग्नो भवते धर्मात् तका मोक्षञ्च भिन्तते इतपतरव सिर यो यदि मोहाद्यास्यते सभापेयाम भवते सहस्रा वर्धनाध्यय्यं कामम नीते तंदमनेन साधजेट अनेन गणपतिमबि سنجते सवा आकमे भवते चतुर्थ्यामण संजपते सविध्यावाम भवते इत्यतर्वणवाद्यं ब्रह्माद्यावरणं विद्यात् न विपेदिकता च नेते यो धूर्वाङ्कुरे यजते स्रवैः भवते योलाजेर लाजेर्यजते सयसो वां भवते समेधा वां भवते यो, यो मोदसहस्रे यजते स वाञ्च्छितपलमाक्नोते यस्याजः समुद्भिर्यजते स सर्वं लभते सर्वं लभते अष्टो ब्राह्मणान सम्यग्राहैत्वा सूर्यवच्चस्ये भवते सूर्यग्रहे महानत्या प्रतिमा सन्नितो वाजत्वा सिद्धमन्त्रो भवते महाविज्ञा आ प्रमुच्यते महादोषा आ प्रमुच्यते महापापा आ प्रमुच्यते महाप्रत्यवाया आ प्रमुच्यते स सर्वविद्ववते ये य एवम बेता इत्य ओम भद्रंगर्ने मिस्रुण्या मधेवा हा भद्रंबस्ये माक्षभरेजत्रा हा श्रीरंगे सुष्टवाहुमस्तनो भेहे विषय मधेवकी तय्यतायुह सुष्टनेयिंद्राव्रदस्त्रवा हा सुष्टिनपुषा व्यवेदा हा सुष्टिनस्ताक्षो अरिष्टने मिहे सुष्टिनो ब्रजस्पदर्ददो ओम शांति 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 वस्त्रेज्ञों भीतर आभर नहाते ईमान अक्षतान समर्पयामे गंधांदार यामे हरिद्राग मसमर्पयामे पुष्पाभाना समर्पयामे पुष्पै हे पूजयामे ओम हाम सुमका यन्महे ओम हाम एकरंता यन्महे ओम हाम कबीला यन्महे ओम हाम गजकर्णका यन्महे ओम हाम लंबोदरा यन्महे ओम हा विघ्न राजा ये नम ओम हा धूम केतवे नम है ओम हा गणा दक्षा ये ओम हा अंबिगा ये नम ओम हा पालचंद्रा ये नम ओम हां गजारना ये नम ओम हा वक्रदुंडा ये नम ओम हा सूर्पकर्णा ये नम ओम हा हेरंभा ये नम ओम हा स्कंदबोर्वजा ये नम है सिद्धि विनायमूर्तये ॐ हां हरिद्रागणपतये नमः नानावित परिमिल पुष्पाणि समर्पयामि वों ॐ धूपमाघ्राभयामि ॐ दूरसि दूर्वं दूर्वदय्यो ओस्मान् धूर्वदितं धू ओर्वजं वयं धूर्वामस्तं देवानामसे सस्तितमं पप्रितमं जुस्ततमं मण्डितमं देवहोतममकृतमसाविद्धानन्द्रिमस्व